भूतं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु फालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरं शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वदुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृत् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः शक्तिनी पातु दीनार्थ शरणागतवत्सलः ऊरू महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणस्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्।